हिमालयस्य समीपे एकः सरोवरः आसीत्। तस्य सरोवरस्य समीपे एकः बकः अवसत्। कालान्तरे सः बकः वृद्धः अभवत्, अतः सः मत्स्यान् ग्रहीतुम् असमर्थः अभवत्। अनन्तरं बकः स्वस्य जीवनस्य रक्षणाय एकम् उपायम् अचिन्तयत्। उपायानुसारं बकः सरोवरस्य समीपे उपविश्य रोदितुम् आरभत। तदा एकः कर्कटकः बकम् अपश्यत्। सः बकम् अपृच्छत्, भो बक, भवान् किमर्थं रोदनं करोति इति। बकः तस्य प्रश्नस्य उत्तरम् अयच्छत्, कर्कटक, अस्मिन् वत्सरे वृष्टिः न भविष्यति, अतः जलस्य न्यूनतया वयं पीडिताः भविष्यामः। अतः एव अहं रोदनं करोमि इति। कर्कटकः अपि दुःखितः, इदानीं किं कुर्मः इति बकस्य निकटे उपायम् अपृच्छत्। बकः अवदत्, अहं जलपूर्णम् अन्यं सरोवरं जानामि, तत्र वयं गत्वा जीवामः इति। कर्कटकः, तर्हि भवानेव मम बन्धुजनानां च रक्षणं करोतु इति अवदत्। वञ्चकः बकः एकैकस्मिन् दिने एकं कर्कटकं नीत्वा अखादयत्। वञ्चकस्य विषये विश्वासः न करणीयः।